राधे राधे। प्रिय दर्शकों, माँ भगवती शीतला माता का यह अद्भुत एवं महाशक्तिशाली स्तोत्र है। जिसके घर में भूत प्रेत एवं ऊपरी बाधा हो या जिसके घर में सदैव अमंगल होता हो, तो उस साधक को इस स्तोत्र का नित्य पाठ करना चाहिए, क्योंकि माँ भगवती शीतला माता उसके संपूर्ण संकटों का नाश करती हैं एवं उसके घर में धन धान्य की वर्षा करती हैं तथा उसके घर में सदैव मंगल होता है। यदि चैनल में नए हैं तो चैनल को सब्सक्राइब अवश्य कर लें। आइए प्रारंभ करते हैं। श्री शीतलाष्टकम विनियोगः। ओम अस्य श्री शीतला स्तोत्र मंत्रस्य महादेव ऋषिः अनुष्टुप् छन्दः शीतला देवता लक्ष्मी बीजं भवानी शक्तिः सर्वविस्फोटक निवृत्तये जपे विनियोगः। ईश्वर उवाच वन्देऽहं शीतलां देवीं रासभस्थां दिगम्बरां मार्जनीकलशोपेतां शूर्पालङ्कृतमस्तकां वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यामासाद्य निवर्तेत विस्फोटकभयमहत्। शीतले शीतले चेति यो ब्रूयाद्दाहपीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यति। यस्त्वामुदकमध्ये तु धृत्वा पूजयते नरः विस्फोटकभयं घोरं गृहे तस्य न जायते। शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च प्रणष्टचक्षुषः पुंस्त्वा माहुर्जीवनौषधम्। शीतले तनुजान् रोगा नृणां हरसि दुस्त्यजान् विस्फोटकविदीर्णानां त्वमेकामृतवर्षिणी। गलगण्डाग्रहारोगा ये चान्ये दारुणा नृणां त्वदनुध्यानमात्रेण शीतले यान्ति संक्षयम्। न मन्त्रो नौषधं यस्य पागरोगस्य विद्यते त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवतां। मृणालतन्तुसदृशीं नाभिहृन्मध्ये संस्थितां यस्त्वां सञ्चितयेद्देवी तस्य मृत्युर्न जायते। अष्टकं शीतला देव्या यो नरः प्रपठेत् सदा विस्फोटकमयं घोरं गृहे तस्य न जायते। श्रोतव्यं पठितव्यं च श्रद्धाभक्तिसमन्वितैः उपसर्गविनाशाय परं स्वस्त्ययनं महत्। शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलायै नमो नमः। रासवो गर्दभश्चैव खरो वैशाखनन्दनः शीतलावाहनश्चैव दूर्वाङ्कन्दनिकृन्तनः। एतानि खरनामानि शीतलाग्रे तु यः पठेत् तस्य गेहे शिशूनां च शीतलारुं न जायते। शीतलाष्टकमेवेदं न देयं यस्य कस्यचित् दातव्यं च सदा तस्मै श्रद्धाभक्तियुताय वै इति स्कन्दपुराणे शीतलाष्टक स्तोत्रं सम्पूर्णम्। श्री शीतलाष्टकं विनियोगः। ओम अस्य श्री शीतला स्तोत्र मंत्रस्य महादेव ऋषिः अनुष्टुप् छन्दः शीतला देवता लक्ष्मी बीजं
भवानी शक्तिः सर्वविस्फोटकनिवृत्तये जपे विनियोगः। ईश्वर उवाच वन्देऽहं शीतलां देवीं रासभस्थां दिगम्बरां मार्जनीकलशोपेतां शूर्पालङ्कृतमस्तकां। वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यामासाद्य निवर्तेत विस्फोटकभयमहत्। शीतले शीतले चेति यो ब्रूयाद्दाहपीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यतिः। यस्त्वामुदकमध्ये तु धृत्वा पूजयते नरः विस्फोटकभयं घोरं गृहे तस्य न जायते। शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च प्रणष्टचक्षुषः पुंस्त्वा माहुर्जीवनौषधम्। शीतले तनुजान् रोगा नृणां हरसि दुस्त्यजान् विस्फोटकविदीर्णानां त्वमेकामृतवर्षिणी। गलगण्डाग्रहारोगा ये चान्ये दारुणा नृणां त्वदनुध्यानमात्रेण शीतले यान्ति संक्षयम्। न मन्त्रो नौषधं यस्य पागरोगस्य विद्यते त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवतां। मृणालतन्तुसदृशीं नाभिहृन्मध्ये संस्थितां यस्त्वां सञ्चितयेद्देवी तस्य मृत्युर्न जायते। अष्टकं शीतला देव्या यो नरः प्रपठेत् सदा विस्फोटकमयं घोरं गृहे तस्य न जायते। श्रोतव्यं पठितव्यं च श्रद्धाभक्तिसमन्वितैः उपसर्गविनाशाय परं स्वस्त्ययनं महत्। शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलायै नमो नमः। रासवो गर्दभश्चैव खरो वैशाखनन्दनः शीतलावाहनश्चैव दूर्वाङ्कन्दनिकृन्तनः। एतानि खरनामानि शीतलाग्रे तु यः पठेत् तस्य गेहे शिशूनां च शीतलारुन्न जायते। शीतलाष्टकमेवेदं न देयं यस्य कस्यचित् दातव्यं च सदा तस्मै श्रद्धाभक्तियुताय वै। इति स्कन्दपुराणे शीतलाष्टकस्तोत्रं सम्पूर्णम्। श्रीशीतलाष्टकं विनियोगः। ॐ अस्य श्रीशीतलास्तोत्रमन्त्रस्य महादेव ऋषिः अनुष्टुप्-छन्दः शीतला देवता लक्ष्मी बीजं भवानी शक्तिः सर्वविस्फोटकनिवृत्तये जपे विनियोगः। ईश्वर उवाच वन्देऽहं शीतलां देवीं रासभस्थां दिगम्बरां मार्जनीकलशोपेतां शूर्पालङ्कृतमस्तकां। वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यामासाद्य निवर्तेत विस्फोटकभयमहत्। शीतले शीतले चेति यो ब्रूयाद्दाहपीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यतिः। यस्त्वामुदकमध्ये तु धृत्वा पूजयते नरः विस्फोटकभयं घोरं
गृहे तस्य न जायते शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च प्रणष्टचक्षुषः पुंस्त्वा माहुर्जीवनौषधं शीतले तनुजान् रोगा नृणां हरसि दुस्त्यजान् विस्फोटकविदीर्णानां त्वमेकामृतवर्षिणी गलगण्डाग्रहारोगा ये चान्ये दारुणा नृणां त्वदनुध्यानमात्रेण शीतले यान्ति संक्षयं न मन्त्रो नौषधं यस्य पागरोगस्य विद्यते त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवतां मृणालतन्तुसदृशीं नाभिरन्मध्ये संस्थितां यस्त्वां सञ्चितयेद्देवी तस्य मृत्युर्न जायते अष्टकं शीतला देव्या यो नरः प्रपठेत् सदा विस्फोटकमयं घोरं गृहे तस्य न जायते श्रोतव्यं पठितव्यं च श्रद्धाभक्तिसमन्वितैः उपसर्गविनाशाय परं स्वस्त्ययनं महत् शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलायै नमो नमः रासवो गर्दभश्चैव खरो वैशाखनन्दनः शीतलावाहनश्चैव दूर्वाङ्कन्दनिकृन्तनः एतानि खरनामानि शीतलाग्रे तु यः पठेत् तस्य गेहे शिशूनां च शीतलारुं न जायते शीतलाष्टकमेवेदं न देयं यस्य कस्यचित् दातव्यं च सदा तस्मै श्रद्धाभक्तियुताय वै इति स्कन्दपुराणे शीतलाष्टकस्तोत्रं सम्पूर्णम्। श्रीशीतलाष्टकं विनियोगः। ॐ अस्य श्रीशीतलास्तोत्रमन्त्रस्य महादेवऋषिः अनुष्टुप्-छन्दः शीतला देवता लक्ष्मीबीजं भवानी शक्तिः सर्वविस्फोटकनिवृत्तये जपे विनियोगः। ईश्वर उवाच वन्देऽहं शीतलां देवीं रासभस्थां दिगम्बरां मार्जनीकलशोपेतां शूर्पालङ्कृतमस्तकां वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यामासाद्य निवर्तेत विस्फोटकभयमहत् शीतले शीतले चेति यो ब्रूयाद्दाहपीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यति यस्त्वामुदकमध्ये तु धृत्वा पूजयते नरः विस्फोटकभयं घोरं गृहे तस्य न जायते शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च प्रणष्टचक्षुषः पुंस्त्वा माहुर्जीवनौषधं शीतले तनुजान् रोगा नृणां हरसि दुस्त्यजान् विस्फोटकविदीर्णानां त्वमेकामृतवर्षिणी गलगण्डाग्रहारोगा ये चान्ये दारुणा नृणां त्वदनुध्यानमात्रेण शीतले यान्ति संक्षयं न मन्त्रो नौषधं यस्य पागरोगस्य विद्यते त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवतां मृणालतन्तुसदृशीं नाभिरन्मध्ये संस्थितां
यस्त्वां सञ्चितयेद्देवी तस्य मृत्युर्न जायते। अष्टकं शीतला देव्या यो नरः प्रपठेत् सदा विस्फोटकमयं घोरं ग्रहे तस्य न जायते। श्रोतव्यं पठितव्यं च श्रद्धा भक्तिसमन्वितैः उपसर्गविनाशाय परं स्वस्त्ययनं महत्। शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलायै नमो नमः। रासवो गर्दभश्चैव खरो वैशाखनन्दनः शीतलावाहनश्चैव दूर्वाङ्कन्दनिकृन्तनः। एतानि खरनामानि शीतलाग्रे तु यः पठेत् तस्य गेहे शिशूनां च शीतलारुन्न जायते। शीतलाष्टकमेवेदं न देयं यस्य कस्यचित् दातव्यं च सदा तस्मै श्रद्धा भक्तियुताय वै। इति स्कन्दपुराणे शीतलाष्टक स्तोत्रं सम्पूर्णम्। श्रीशीतलाष्टकं विनियोगः। ॐ अस्य श्रीशीतला स्तोत्रमन्त्रस्य महादेव ऋषिः अनुष्टुप्-छन्दः शीतला देवता लक्ष्मी बीजं भवानी शक्तिः सर्वविस्फोटकनिवृत्तये जपे विनियोगः। ईश्वर उवाच वन्देऽहं शीतलां देवीं रासभस्थां दिगम्बरां मार्जनीकलशोपेतां शूर्पालङ्कृतमस्तकां। वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यामासाद्य निवर्तेत विस्फोटकभयमहत्। शीतले शीतले चेति यो ब्रूयाद्दाहपीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यति। यस्त्वामुदकमध्ये तु धृत्वा पूजयते नरः विस्फोटकभयं घोरं ग्रहे तस्य न जायते। शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च प्रणष्टचक्षुषः पुंस्त्वा माहुर्जीवनौषधम्। शीतले तनुजान् रोगा नृणां हरसि दुस्त्यजान् विस्फोटकविदीर्णानां त्वमेकामृतवर्षिणी। गलगण्डाग्रहारोगा ये चान्ये दारुणा नृणां त्वदनुध्यानमात्रेण शीतले यान्ति संक्षयम्। न मन्त्रो नौषधं यस्य पागरोगस्य विद्यते त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवतां। मृणालतन्तुसदृशीं नाभिहृन्मध्ये संस्थितां यस्त्वां सञ्चितयेद्देवी तस्य मृत्युर्न जायते। अष्टकं शीतला देव्या यो नरः प्रपठेत् सदा विस्फोटकमयं घोरं ग्रहे तस्य न जायते। श्रोतव्यं पठितव्यं च श्रद्धा भक्तिसमन्वितैः उपसर्गविनाशाय परं स्वस्त्ययनं महत्। शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलायै नमो नमः। रासवो गर्दभश्चैव खरो वैशाखनन्दनः शीतलावाहनश्चैव दूर्वाङ्कन्दनिकृन्तनः। एतानि खरनामानि शीतलाग्रे तु यः पठेत्
तस्य गेहे शिशूनां च शीतलारुन्न जायते। शीतलाष्टकमेवेदं न देयं यस्य कस्यचित् दातव्यं च सदा तस्मै श्रद्धा भक्तियुताय वै इति स्कंदपुराणे शीतलाष्टक स्तोत्रम संपूर्णम्। श्री शीतलाष्टकं विनियोगः। ओम अस्य श्री शीतला स्तोत्र मंत्रस्य महादेव ऋषिः अनुष्टुप् छन्दः शीतला देवता लक्ष्मी बीजं भवानी शक्तिः सर्वविस्फोटक निवृत्तये जपे विनियोगः। ईश्वर उवाच वन्देऽहं शीतलां देवीं रासभस्थां दिगम्बरां मार्जनीकलशोपेतां शूर्पालङ्कृतमस्तकां वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यामासाद्य निवर्तेत विस्फोटकभयमहत्। शीतले शीतले चेति यो ब्रूयाद्दाहपीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यति। यस्त्वामुदकमध्ये तु धृत्वा पूजयते नरः विस्फोटकभयं घोरं गृहे तस्य न जायते। शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च प्रणष्टचक्षुषः पुंस्त्वा माहुर्जीवनौषधम्। शीतले तनुजान् रोगा नृणां हरसि दुस्त्यजान् विस्फोटकविदीर्णानां त्वमेकामृतवर्षिणी। गलगण्डाग्रहारोगा ये चान्ये दारुणा नृणां त्वदनुध्यानमात्रेण शीतले यान्ति संक्षयम्। न मन्त्रो नौषधं यस्य पागरोगस्य विद्यते त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवतां। मृणालतन्तुसदृशीं नाभिहृन्मध्ये संस्थितां यस्त्वां सञ्चितयेद्देवी तस्य मृत्युर्न जायते। अष्टकं शीतला देव्या यो नरः प्रपठेत् सदा विस्फोटकमयं घोरं गृहे तस्य न जायते। श्रोतव्यं पठितव्यं च श्रद्धाभक्तिसमन्वितैः उपसर्गविनाशाय परं स्वस्त्ययनं महत्। शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलायै नमो नमः। रासवो गर्दभश्चैव खरो वैशाखनन्दनः शीतलावाहनश्चैव दूर्वाङ्कन्दनिकृन्तनः। एतानि खरनामानि शीतलाग्रे तु यः पठेत् तस्य गेहे शिशूनां च शीतलारुन्न जायते। शीतलाष्टकमेवेदं न देयं यस्य कस्यचित् दातव्यं च सदा तस्मै श्रद्धा भक्तियुताय वै इति स्कंदपुराणे शीतलाष्टक स्तोत्रम संपूर्णम्। श्री शीतलाष्टकं विनियोगः। ओम अस्य श्री शीतला स्तोत्र मंत्रस्य महादेव ऋषिः अनुष्टुप् छन्दः शीतला देवता लक्ष्मी बीजं भवानी शक्तिः सर्वविस्फोटक निवृत्तये जपे विनियोगः। ईश्वर उवाच वन्देऽहं शीतलां देवीं
रासभस्थां दिगंबरां मार्जनीकलशोपेतां शूर्पालङ्कृतमस्तकां वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यामासाद्य निवर्तेत विस्फोटकभयमहत् शीतले शीतले चेति यो ब्रूयाद्दाहपीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यति यस्त्वामुदकमध्ये तु धृत्वा पूजयते नरः विस्फोटकभयं घोरं गृहे तस्य न जायते शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च प्रणष्टचक्षुषः पुंस्त्वा माहुर्जीवनौषधं शीतले तनुजान् रोगा नृणां हरसि दुस्त्यजान् विस्फोटकविदीर्णानां त्वमेकामृतवर्षिणी गलगण्डाग्रहारोगा ये चान्ये दारुणा नृणां त्वदनुध्यानमात्रेण शीतले यान्ति संक्षयं न मन्त्रो नौषधं यस्य पागरोगस्य विद्यते त्वमेकां शीतले धात्रीं नान्यां पश्यामि देवतां मृणालतन्तुसदृशीं नाभिहृन्मध्ये संस्थितां यस्त्वां सञ्चितयेद्देवी तस्य मृत्युर्न जायते अष्टकं शीतला देव्या यो नरः प्रपठेत् सदा विस्फोटकमयं घोरं गृहे तस्य न जायते श्रोतव्यं पठितव्यं च श्रद्धाभक्तिसमन्वितैः उपसर्गविनाशाय परं स्वस्त्ययनं महत् शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलायै नमो नमः रासवो गर्दभश्चैव खरो वैशाखनन्दनः शीतलावाहनश्चैव दूर्वाङ्कन्दनिकृन्तनः एतानि खरनामानि शीतलाग्रे तु यः पठेत् तस्य गेहे शिशूनां च शीतलारुन्न जायते शीतलाष्टकमेवेदं न देयं यस्य कस्यचित् दातव्यं च सदा तस्मै श्रद्धाभक्तियुताय वै इति स्कंदपुराणे शीतलाष्टक स्तोत्रम संपूर्ण। प्रिय दर्शकों, माँ भगवती शीतला माता का यह अत्यंत शक्तिशाली स्तोत्र है। इस स्तोत्र को जो साधक नित्य पाठ करता है या श्रवण करता है, माँ शीतला देवी सदैव उसके घर के समस्त अमंगलों का नाश करती हैं। पूरा वीडियो देखने के लिए धन्यवाद। यदि चैनल में नए हैं तो चैनल को सब्सक्राइब अवश्य कर लें, साथ ही बेल आइकन प्रेस करें एवं कमेंट बॉक्स में अपनी राय अवश्य दें। मिलते हैं अगली वीडियो में, तब तक के लिए जय श्री कृष्ण, जय श्री राधे।